हरि ओं नारायणीयं ध्यानश्लोका 12 गङ्गा गीता च गायत्री अपि च तुलसिका गोपिका चन्दनं तत् सालग्रामाभिपूजा परपुरुष तथा एकादशी नामवर्णाः एतान्यष्टाप्ययत्नान्ययि कलिसमये त्वत्प्रसादप्रवृद्ध्या क्षिप्रं मुक्तिप्रधानीत्यभिदधर्षयः तेषु मां सज्जयेथाः गङ्गा गीता च गायत्री अपि च तुलसिका गोपिका चन्दनं तत् सालग्रामाभिपूजा परपुरुष तथा एकादशी नामवर्णाः एतान्यष्टाप्ययत्नान्ययि कलिसमये त्वत्प्रसादप्रवृद्ध्या क्षिप्रं मुक्तिप्रधानीत्यभिदधर्षयः तेषु मां सज्जयेथाः हरि ओम्।